ऋषयो ऊचुः सर्वशास्त्रार्थ तत्त्वज्ञ सर्वलोकोपकारक वयं चातिथयः प्राप्ता आतिथेयोऽसि सुव्रत ज्ञानदानेन संसारसागरात् तारयस्व नः कलौ कलुषचित्ताये नराः पापरताः सदा केन स्तोत्रेण मुच्यन्ते सर्वपातकबन्धनात् इष्टसिद्धिकरं पुण्यं दुःखदारिद्र्यनाशनम् सर्वरोगहरं स्तोत्रं सूतनो वक्तुमर्हसि। श्रीसूत उवाच शृणुध्वं ऋषयः सर्वे नैमिषारण्यवासिनः तत्त्वज्ञानतपोनिष्ठाः सर्वशास्त्रविशारदाः स्वयंभुवा पुरा प्रोक्तं नारदाय महात्मने तदहं सम्प्रवक्ष्यामि श्रोतुं कौतूहलं यदि। ऋषय ऊचुः किमहा भगवान् ब्रह्मा नारदाय महात्मने सूतपुत्र महाभागा वक्तुमर्हसि साम्प्रतम्। श्रीसूत उवाच दिव्यसिंहासनासीनं सर्वदेवैरभिष्टुतं साष्टाङ्गं प्रणिपत्यैनं ब्रह्माणं भुवनेश्वरम् नारदः परिपप्रच्छा कृताञ्जलिरुपस्थितः। नारद उवाच लोकनाथ सुरश्रेष्ठ सर्वज्ञ करुणाकर षण्मुखस्य परं स्तोत्रं पावनं पापनाशनम् हे धातः पुत्रवात्सल्यात् तद्वद प्रणताय मे उपदिश्यतु मामेवं रक्ष रक्ष कृपानिधे। ब्रह्मोवाच शृणु वक्ष्यामि देवर्षे स्तव राजमिदं परम् मातृकामालिकायुक्तं ज्ञानमोक्षसुखप्रदम् सहस्राणि च नामानि षण्मुखस्य महात्मनः यानि नामानि दिव्यानि दुःखरोगहराणि च तानि नामानि वक्ष्यामि कृपया त्वयि नारद जपमात्रेण सिद्ध्यन्ते मनसा चिन्तितान्यपि इहामुत्र परं भोगं लभते नात्र संशयः इदं स्तोत्रं परं पुण्यं कोटियज्ञफलप्रदम् सन्देहो नात्र कर्तव्यः शृणु मे निश्चितं वचः। ॐ अस्य श्रीसुब्रह्मण्य सहस्रनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता शरजन्माक्षय इति बीजम् शक्तिधरोक्षय इति शक्तिः कार्तिकेय इति कीलकम् क्रौञ्चधर इति कीलकम् शिखिवाहन इति कवचम् षण्मुखाय इति ध्यानम् श्रीसुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् ध्यायेच्छण्मुखमिन्दुकोटिसदृशं रत्नप्रभाशोभितम् बालार्कद्युतिषट्किरीटविलसत्केयूरहारान्वितम् कर्णालम्बितकुण्डलप्रविलसत्कण्डस्थलाशोभितम् काञ्चीकङ्कणकिङ्किणीरवयुतं शृङ्गारसारोदयम् ध्यायेदीप्सितसिद्धिदं शिवसुतं श्रीद्वादशाक्षं गुहम् खेटं कुक्कुटमङ्कुशं च वरदं पाशं धनुश्चक्रकम्
वज्रं शक्तिमसिं च शूलमभयं दोर्भिधृतं षण्मुखं देवं चित्रमयूरवाहनगतं चित्राम्बरालङ्कृतम् अथ श्रीसुब्रह्मण्यसहस्रनामस्तोत्रम् अचिन्त्यशक्तिरनघस्त्वक्षोभ्यस्त्वपराजितः अनाथवत्सलो मेघस्त्वशोकोऽप्यचरो भयः अत्युदारो ह्यगहरस्त्वग्रगण्यो द्विजासुतः अनन्तमहिमापारोऽनन्तसौख्यप्रदो व्ययः अनन्तमोक्षदो नादिरप्रमेयोऽक्षरोच्युतः अकल्मषोऽभिरामोऽग्रधुर्यश्चामितविक्रमः अनाथनाथो ह्यमलो ह्यप्रमत्तो मरप्रभुः अरिन्दमोऽखिलाधारस्त्वणिमादिगुणोऽग्रणीः अचञ्चलो मरस्तुत्यो ह्यकलङ्कोऽमितासनः अग्निभोरणवद्याङ्गो ह्युद्भुतो भीष्टदायकः अतीन्द्रियो प्रमेयात्मा ह्युद्धृस्यो व्यक्तलक्षणः आपद्विनाशकस्त्वार्याढ्यागमसंस्तुतः आर्तसंरक्षणस्वाध्य आनन्दस्त्वार्यसेवितः आश्रितेष्टार्थवरदानन्द्यात्तफलप्रदः आश्चर्यरूपानन्दापन्नार्तिविनाशनः इभवक्त्रानुजस्त्विष्टा इभासुरहरात्मजः इतिहासश्रुतिस्तुत्या इन्द्रभोगफलप्रदः इष्टापूर्तफलप्राप्तिरिष्टेष्टवरदायकः इहामुत्रेष्टफलदा इष्टदस्त्विन्द्रवन्दितः ईडनेयस्त्वेषपुत्रा ईप्सितार्थप्रदायकः एति भीतिहरश्चेट्या ईषणात्रयवच्चितः उदारकीर्तिरुद्योगे चोत्कृष्टोरुपराक्रमः उत्कृष्टशक्तिरुत्साहा उदारश्चोत्सवप्रियः उज्जृम्भवुद्भवश्चोग्रावुदग्रश्चोग्रलोचनः उन्मत्त उग्रशमनावुद्वेगग्नोरगेश्वरः उरुप्रभावश्चोदीर्णा उमापुत्र उदारधीः ऊध्वरेतः सुतस्तोध्वा गतिदस्तो च पालकः ऊचितस्तोध्वगस्तोध्वा ऊध्वलोकैकनायकः ऊर्जावानोचितोदारा ऊचितोचितशासनः ऋषिदेवगणस्तुत्यारुणत्रयविमोचनः ऋजुरूपो ह्युजकरा ऋजुमार्गप्रदर्शनः ऋतंभरो ऋजुप्रीता वृषभस्तृद्धितस्तृतः लुलितोद्धारको लोतभवपाशप्रभञ्जनः एणाङ्कधर सत्पुत्रा एकयेनो विनाशनः ऐश्वर्यतश्चैन्द्रभोगी चैतिह्यश्चैन्द्रवन्दितः ओजस्वी चौषधिस्थानमोजोदश्चौदनप्रदः औदार्यशील औमेया औग्रौन्नत्यदायकः औदार्य औषधकरा औषधं चौषधाकरः अंशुमानं सुमालीट्याम्बिकातनयोन्नदः अन्धकारिसुतोऽन्धत्वाहारी चाम्बुजलोचनः अस्तमयो मराधेशो ह्यस्पष्टो स्तोकपुण्यदः हस्तामित्रोस्तरूपश्चास्कलत्सुगतिदायकः कार्तिकेयः कामरूपः कुमारः क्रौञ्चधारणः कामदः कारणं काम्यः कमनीयः कृपाकरः काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः
कीर्तिकृत्कुक्कुटधरः कूटस्थ कुवलेक्षणः कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः कुशानुसम्भवः क्रूरः क्रूरज्ञः कलितापहृत् कामरूपः कल्पतरुः कान्तकामितदायकः कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः कलुषज्ञः क्रियाशक्तिः कठोरः कवचीकृति कोमलाङ्गः कुशप्रीतः कुत्सितज्ञः कलाधरः ख्यातः खेटधरः खड्गी खट्वाङ्गी खलनिग्रहः ख्यातिप्रदः खेचरेशः ख्यातिः खेचरस्तुतः खरतापहरः स्वस्थः खेचर खेचराश्रयः खण्डेन्दुमौलितनयः खेलः खेचरपालकः खस्थलः खण्डितार्कश्च खेचरीजनपूजितः गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः गतिप्रदो गुणनिधिः गम्भीरो गिरिजात्मजः गूढरूपो गदहरो गुणाधीशो गुणाग्रणीः गोधरो गहनो गुप्तो गर्वज्ञो गुणवर्धनः गुह्यो गुणज्ञो गीतिज्ञो गतातङ्को गुणाश्रयः गत्यपत्यप्रियो गुण्यो गोस्तुतो गगनेचरः गणनीयचरित्रश्च गतक्लेशो गुणार्णवः घूर्णिताक्षो घृणिनिधिः घनगम्भीरघूषणः घण्टानादप्रियो घोषो घोराघौखविनाशनः घनानन्दो घर्महन्ता घृणावान् घृष्टिपातकः घृणी घृणाकरो घोरो घोरदैत्यप्रहारकः घटितैश्वर्यसन्दोहो घनाथो घनसङ्क्रमः चित्रकृच्चित्रवर्णश्च चञ्चलश्च फलद्युतिः चिन्मयश्चित्स्वरूपश्च चिरानन्दश्चिरन्तनः चित्रकेलिश्चित्रतरश्चिन्तनीयश्च मत्कृतिः चोरग्नश्चतुरश्चारुश्चामेकरविभूषणः चन्द्रार्ककोटिसदृशश्चन्द्रमौलितनूभवः छादिताङ्गश्चद्महन्ता छेदिताखिलपातकः छेदीकृततमः क्लेशश्चत्रीकृतमहायशाः छादिताशेषसन्तापश्छुतिरामृतसागरः छन्नत्रैगुण्यरूपश्च छातेहश्छिन्नसंशयः छन्दोमयश्छन्दगामी छिन्नपाशश्च विच्छदः जगद्धितो जगत्पूज्यो जगज्येष्ठो जगन्मयः जनको जाह्नवी सूनुर्जितामित्रो जगद्गुरुः जयी जितेन्द्रियो जैत्रो जरामरणवर्जितः ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः जम्भारिवन्द्यो जयदो जगज्जनमनोहरः जगदानन्दजनको जनजाड्यापहारकः जपाकुसुमसङ्कासो जनलोचनशोभनः जनेश्वरो जितक्रोधो जनजन्मनिबर्हणः जयदो जन्तुतापज्ञो जितदैत्यमहाव्रजः जितमायो जितक्रोधो जितसङ्गो जनप्रियः झुञ्झुनिलमहावेगो झुरिताशेषपातकः
झुच्छरे कृतदैत्यौघो झुल्लरे वाद्यसम्प्रियः ज्ञानमूर्ति ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः टङ्काररुत्तविभव टङ्कवज्रध्वजाङ्कितः टङ्किताखिललोकश्चाटङ्कितैनस्तमोरविः डम्बरप्रभवो डम्भो डम्बोडमरुकप्रियः डमरोत्कटसन्नादो डिम्भरूपस्वरूपकः धक्कानादप्रीतिकरो ढालितासुरसङ्कुलः धौकितामरसन्दोहो ढुण्ढिविघ्नेश्वरानुजः तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः त्रयीमयस्त्रिकालज्ञस्त्रिमूर्तिस्त्रिगुणात्मकः त्रिदशेषस्तारकारिस्तापज्ञस्तापसप्रियः तुष्टिदस्तुष्टिकृत्तीक्ष्णस्तपोरूपस्त्रिकालवित् स्तोतास्तव्यस्तव प्रीतस्तुतिस्तोत्रं स्तुतिप्रियः स्थितस्थायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः स्थविष्ठस्थविरस्थूलस्थानदस्थैर्यदस्थिरः दान्तोदयापरो दाता दुरितज्ञो दुरासदः दर्शनीयो दयासारो देवदेवो दयानिधिः दुराधर्षो दुर्विगाह्यो दक्षो दर्पणशोभितः दुर्धरो दानशीलश्च द्वादशाक्षो द्विषट्भुजः द्विषट्कर्णो द्विषट्बाहुर्तेन सन्तापनाशनः दन्दशोकेश्वरो देवो देव्यो देव्याकृतितमः दीर्घवृत्तो दीर्घबाहुर्दीर्घदृष्टिर्धिवस्पतिः दण्डो दमयिता दर्पो देवसिंहो दृढव्रतः दुर्लभो दुर्गमो दीप्तो दुष्प्रेक्ष्यो दिव्यमण्डनः दुरोदरज्ञो दुःखज्ञो दुरारिज्ञो दिशाम्पतिः दुर्जयो देवसेनेशो दुर्ज्ञेयो दुरतिक्रमः दम्भो दृप्तश्च देवर्षिदैवज्ञो दैवचिन्तकः धुरन्धरो धर्मपरो धनदो धृतिवर्धनः धर्मेशो धर्मशास्त्रज्ञो धन्वी धर्मपरायणः धनाध्यक्षो धनपति धृतिमान् धूतकल्भिषः धर्महेतुर्धर्मशूरो धर्मकृद्धर्मविध्रुवः धाता धीमान् धर्मचारी धन्यो धुर्यो धृतव्रतः नित्योत्सवो नित्यतृप्तो निर्लेपो निश्चलात्मकः निरवध्यो निराधारो निष्कलङ्को निरञ्जनः निर्ममो निरहङ्कारो निर्मोहो निरुपद्रवः नित्यानन्दो निरातङ्को निष्प्रपञ्चो निरामयः निरवध्यो निरीहश्च नित्यशो निर्मलात्मकः नित्यानन्दो निच्चरेशो निस्सङ्गो निगमस्तुतः निष्कण्टको निरालम्बो निष्प्रत्योहो निरुद्भवः नित्यो नियतकल्याणो निर्विकल्पो निराश्रयः नेता निधिर्णैकरूपो निराकारो नदीसुतः पुलिन्दकन्या रमणः पुरुजित्परमप्रियः प्रत्यक्षमूर्तिः प्रत्यक्षः परेशः पूर्णपुण्यदः पुण्याकरः पुण्यरूपः पुण्यः पुण्यपरायणः पुण्योदयः परं ज्योतिः पुण्यकृत् पुण्यवर्धनः
परानन्दः परतरः पुण्यकीर्तिः पुरातनः प्रसन्नरूपः प्राणेशः पन्नगः पापनाशनः प्रणतार्तिहरः पूर्णः पार्वतीनन्दनः प्रभुः पूतात्मा पुरुषः प्राणः प्रभवः पुरुषोत्तमः प्रसन्नः परमस्पष्टः परः परिबृढः परः परमात्मा परब्रह्मा परात्तः प्रियदर्शनः पवित्रः पुष्टिदः पूर्तिः पिङ्गळः पुष्टिवर्धनः पापहारी पाशधरः प्रमत्तासुरशिक्षकः पावनः पावकः पूज्यः पूर्णानन्दः परात्परः पुष्कलः प्रवरः पूर्वः पितृभक्तः पुरोगमः प्राणदः प्राणिजनकः प्रतिष्ठः पावकोद्भवः परब्रह्मस्वरूपश्च परमैश्वर्यकारणम् परद्धितः पुष्टिकरः प्रकाशात्मा प्रतापवान् प्रज्ञापरः प्रकृष्टार्थः पृथुः पराक्रमः फणीश्वरः फणिवरः फणामणिविभूषणः फलदः फलहस्तश्च फुल्लाम्बुजविलोचनः फडुच्चाटितपापौघः फणिलोकविभूषणः बाहुलेयो बृहद्रूपो बलिष्ठो बलवान् बली ब्रह्मेश विष्णुरूपश्च बुद्धो बुद्धिमताम्बरः बालरूपो ब्रह्मगर्भो ब्रह्मचारी बुधप्रियः बहुश्रुतो बहुमतो ब्रह्मण्यो ब्राह्मणप्रियः बलप्रमथनो ब्रह्मा बहुरूपो बहुप्रदः बृहद्भानुतनोद्भूतो बृहत्सेनो विलेशयः बहुबाहुर्बलश्रीमान् बहुदैत्यविनाशकः बिलद्वारान्तरालस्थो बृहच्छक्तिधनुद्धरः बालार्कद्युतिमान् बालो बृहद्वक्षा बृहद्धनुः भव्यो भोगीश्वरो भाव्यो भवनाशो भवप्रियः भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः भ्राजिष्णुर्भावनो भर्ता भीमो भीमपराक्रमः भूतिदो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः भावको भीकरो भीष्मो भावकेष्टो भवोद्भवः भवतापप्रशमनो भोगवान् भूतभावनः भोज्यप्रदो भ्रान्तिनाशो भानुमान् भुवनाश्रयः भूरिभोगप्रदो भद्रो भजनीयोऽभिषग्वरः महासेनो महोदारो महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यो महोत्साहो महाबलः महाभोगी महामाये मेधावी मेखली महान् मुनिस्तुतो महामान्यो महानन्दो महायशाः महोज्जितो माननिधिर्मनोरथफलप्रदः महोदयो महापुण्यो महाबलपराक्रमः मानदो मतिदो माली मुक्ता माला विभूषणः मनोहरो महामुख्यो महद्धिर्मूर्तिमान् मुनिः महोत्तमो महोपायो मोक्षदो मङ्गलप्रदः मुदाकरो मुक्तिदाता महाभोगो महोरगः यशस्करो योगियो निर्योगीश्वर
वरिष्ठो यमिनाम्बरः यशस्वी योगपुरुषो योग्यो योगनिधिर्यमे यतिसेव्यो योगयुक्तो योगविद्योगसिद्धिदः यन्त्रो यन्त्रे च यन्त्रज्ञो यन्त्रवान् यन्त्रवाहकः यातनारहितो योगी योगीशो योगिनाम्बरः रमणीयो रम्यरूपो रसज्ञो रसभावनः रञ्जनो रञ्जितो रागी रुचिरो रुद्रसम्भवः रणप्रियो रणोदारो रागद्वेषविनाशनः रत्नाचिरुचिरो रम्यो रूपलावण्यविग्रहः रत्नाङ्गदधरो रत्नभूषणो रमणीयकः रुचिकृत्रो च मानश्च रञ्जितो रोगनाशनः राजीवाक्षो राजराजो रक्तमाल्यानुलेपनः राजद्वेदागमस्तुत्यो रजः सत्त्वगुणान्वितः रजनीशकलारम्यो रत्नकुण्डलमण्डितः रत्नसन्मौलिशोभाढ्यो रणन्मञ्जीरभूषणः लोकैकनाथो लोकेशो ललितो लोकनायकः लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः लोकबन्धुर्लोकधाता लोकत्रयमहाहितः लोकचूडामणिर्लोकवन्द्यो लावण्यविग्रहः लोकाध्यक्षस्तु लीलावान् लोकोत्तरगुणान्वितः वरिष्ठो वरदो वैद्यो विशिष्टो विक्रमो विभुः विबुधाग्रचरो वस्यो विकल्पपरिवर्जितः विपासो विगतातङ्को विचित्राङ्गो विरोचनः विद्याधरो विशुद्धात्मा वेदाङ्गो विबुधप्रियः वचस्करो व्यापकश्च विज्ञानी विनयान्वितः विद्वत्तमो विरोधिज्ञो वीरो विगतरागवान् वीतभावो विनीतात्मा वेदगर्भो वसुप्रदः विश्वदीप्तिर्विशालाक्षो विजितात्मा विभावनः वेदवेद्यो विधेयात्मा वेददोषश्च वेदवेत् विश्वकर्मा वीतभयो वागीशो वासवाचितः वीरध्वंसो विश्वमूर्तिर्विश्वरूपो वरासनः विशाखो विमलो वाग्मी विद्वान् वेदधरो वटुः वीरचूडामणिर्वीरो विद्येशो विबुधाश्रयः विजये विनये वेत्ता वरीयान् विरजावसुः वीरज्ञो विश्वरो वेद्यो वेगवान् वीर्यवान् वशी वरशीलो वरगुणो विशोको वज्रधारकः शरजन्मा शक्तिधरः शत्रुघ्नः शिखिवाहनः श्रीमान् शिष्टः शुचिः शुद्धः शाश्वतः श्रुतिसागरः शरण्यः शुभदः शर्मा शिष्टेष्टः शुभलक्षणः शान्तः शूलधरः श्रेष्ठः शुद्धात्मा शङ्करः शिवः शितिकण्ठात्मजः शूरः शान्तिदः शोकनाशनः षण्मातुरः षण्मुखश्च षड्गुणैश्वर्यसंयुतः षट्चक्रस्थः षडूर्मिज्ञः षडङ्गश्रुतिपारगः षड्भावरहितः षट्कः षट्शास्त्रस्मृतिपारगः
षड्वर्गदाता षट्ग्रीवः षडरिज्ञः षडाश्रयः षट्किरीटधरः श्रीमान् षडाधारश्च षट्क्रमः षट्कोणमध्यनिलयः षण्डत्वपरिहारकः सेनानी सुभगः स्कन्दः सुरानन्दः सतां गतिः सुब्रह्मण्यः सुराध्यक्षः सर्वज्ञः सर्वतः सुखी सुलभः सिद्धिदः सौम्यः सिद्धेशः सिद्धिसाधनः सिद्धार्थः सिद्धसङ्कल्पः सिद्धसाधुः सुरेश्वरः सुभुजः सर्वदृक्साक्षी सुप्रसादः सनातनः सुधापतिः स्वयं ज्योतिः स्वयं भू सर्वतोमुखः समर्थः सत्कृतिः सूक्ष्मः सघोषः सुखदः सुहृत् सुप्रसन्नः सुरश्रेष्ठः सुशीलः सत्यसाधकः सम्भाव्यः सुमनः सेव्यः सकलागमपारगः सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः सर्वलक्षणसम्पन्नः सत्यधर्मपरायणः सर्वदेवमयः सत्यः सदा मृष्टान्नदायकः सुधापि सुमतिः सत्यः सर्वविघ्नविनाशनः सर्वदुःखप्रशमनः सुकुमारः सुलोचनः सुग्रीवः सुधृतिः सारः सुराराध्यः सुविक्रमः सुरारिघ्नः स्वर्णवर्णः सर्पराजः सदा शुचिः सप्ताचिद्भूः सुरवरः सर्वायुधविशारदः हस्तिचर्माम्बरसुतो हस्तिवाहनसेवितः हस्तचित्रायुधधरो हृताघो हसिताननः हेमभूषो हरिद्वर्णो हृष्टिदो हृष्टिवर्धनः हेमाद्रिभित्तं सरूपो हुङ्कारहतकिल्बिषः हिमाद्रिजाता तनुजो हरिकेशो हिरण्मयः हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हविः हिरण्यवर्णो हितक्रुद्धर्षदो हेमभूषणः हरप्रियो हितकरो हतपापो हरोद्भवः क्षेमदक्षेमकृच्छेम्यः क्षेत्रज्ञक्षामवज्जितः क्षेत्रपालक्षमाधारः क्षेमक्षेत्रक्षमाकरः क्षुत्रज्ञक्षान्तिदक्षेमः क्षितिभूषक्षमाश्रयः क्षालिताघः क्षितिधरः क्षीणसंरक्षणक्षमः क्षणभङ्गुरसन्नद्धः घनशोभिकपर्तकः क्षितिभृन्नाथतनया मुखपङ्कजभास्करः क्षताहितक्षरक्षन्ताक्षतदोषक्षमानिधिः क्षपिताखिलसन्तापक्षपानाथसमाननः इति नाम्नां सहस्राणि षण्मुखस्य च नारद यः पठेत् शृणुयाद्वापि भक्तियुक्तेन चेतसा स सद्यो मुच्यते पापैर्मनोवाक्कायसम्भवैः आयुर्वृत्तिकरं पुंसां स्थैर्यवीर्यविवर्धनम् वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति तस्मात् सर्वात्मना ब्रह्मन् नियमेन जपेत् सुधीः। इति स्कन्दपुराणे ईश्वरप्रोक्ते ब्रह्मनारदसंवादे श्रीसुब्रह्मण्यसहस्रनामस्तोत्रम्।